ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारे आर्हीयप्रकरणे भवामः। प्रकरणस्यास्य तृतीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् तृतीये पाठे वयं नातः परस्य इति सूत्रं पठितवन्तः। अर्थात् परस्य परिमाणाकारस्य वृद्धिः न पूर्वपदस्य तु वा इदादौ प्रत्यये परतः इति तस्य अर्थः अस्माभिः दृष्टः। आर्धप्रस्थिकम् इति उदाहरणद्वयं तत्र साधितं। ततः तत्र प्रत्युदाहरणं दृष्टम्। अतः किम् आर्धकौडविकं तत्र ककारात् परतः अकारः नास्ति उकारः अस्ति इति कृत्वा तत्र तु वृद्धिः भवत्येव गतसूत्रेण। अतः आर्धकौडिकम् इति सूत्रं तत्र इति रूपं तत्र सिद्धं भवति। तदनन्तरम् अतः इत्यत्र तपरः कुतः तपरकरणं कुतः इत्यस्मिन् विषये अपि वयं तत्र पठितवन्तः। तत्र उक्तं तपरः किम् अर्धकार्यां भव अर्धकारी इति एवं खलु। तर्हि तत्र अण इति भवति, तस्य लुक् भवति। तत्र खकारोत्तरवर्ती यः स्वरः सः न अकारः, सः आकारः। अतः तस्य वृद्धेः निषेधः न भवति। तत्र तु वृद्धिः भवत्येव, वृद्धिनिमित्तकत्वं तस्य भवत्येव। किं फलं? यः वर्णः आदौ एव वृद्धिवर्णः वर्तते तस्य वर्णस्य पुनः वृद्धिविधानेन किं प्रयोजनम् इति चेत् तत्र उक्तम् अर्धकारी भार्या इत्यत्र वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवदभावप्रतिषेधो न स्यात्। नाम यदि अत्र वृद्धिनिमित्तकत्वं अस्य आ इत्यस्य न स्यात् तर्हि वृद्धिनिमित्तकस्य च तद्धितस्य रक्तविकारे इत्यनेन सूत्रेण पुंवदभावस्य प्राप्यमाणस्य निषेधः न स्यात्। तत्र अर्धकारभार्यः इति अनिष्टं रूपं स्यात्, अपेक्षितं तु रूपम् अर्धकारी भार्यः इत्येव। अतः एवं रीत्या अत्र अस्य वृद्धिनिमित्तकत्वस्य अपेक्षा वर्तते इति कृत्वा नातः परस्य इत्यस्मिन् सूत्रे अतः इति तपरकरणं कृतं। तेन दीर्घस्य अत्र अथवा आदौ एव वृद्धिविधानस्य अत्र वृद्धिनिमित्तकत्वापायः न भवति, वृद्धिश्च भवत्येव इति एतावान् विशेषः तत्र पठितः। तदनन्तरं शताच्चरण्यतावशते इति सूत्रम् अस्माभिः पठितं। तस्य आर्हीयेषु अर्थेषु शत इत्यस्मात् शब्दात् ठन् प्रत्ययः यत् इति प्रत्ययश्च भवति, न तु शते अर्थे गम्यमाने इति अर्थः दृष्टः। अतः तत्र शतेन क्रीतं शतिकम् इत्येकं रूपं साधितं। किञ्च शत्यम् इति अपरञ्च रूपं तत्र साधितं। रूपद्वयं साधितं। प्रत्युदाहरणमपि तत्र दृष्टम्। अशते किं नाम शतार्थः तत्र गम्यमानः न भवति, गम्यमानः न स्यात् इति। शतार्थः गम्यमानः चेत् तर्हि तु ठन्यतौ न भवतः, तर्हि तु उत्तरसूत्रेण तत्र कनेव भवति इति भावः। अतः तत्र शतं परिमाणम् अस्य इति शतकः सङ्घः इत्येव रूपं तत्र अस्माभिः साधितं। तत्र युक्तिः च दर्शिता। नाम कुतः अत्र ठन् अपि च यत् न भवति। तत्र उक्तम् इह प्रत्ययार्थो वस्तुतः प्रकृत्यर्थां न भिद्यते, नाम भेदो नास्ति। अतः ठन्यतौ न भवतः, नाम शतार्थः एव अत्र प्रकृत्यार्थाभ्यां गम्यमानः भवति इति कृत्वा भेदः न भवति इति कृत्वा ठन्यतौ न भवतः अशते इति वचनसामर्थ्यात् इत्यत्र अस्माभिः विस्तरेण चर्चा च कृता। तदनन्तरं
असमासे इत्यस्य अत्र अनुवर्तनं भवति। अतः समासे तु नाम असमासे एव ठन्यतौ, समासे तु ठन्यतौ न भवतः द्विशतेन क्रीतं द्विशतकम् इत्येव रूपं भवति इति तत्र पठितम्। इति एतावान् विषयः अस्माभिः शताच्च ठन्यता वशते इत्यत्र पठितः। अधुना तावत् अस्माभिः अग्रिमः पाठः पठनीयः आसीत्। एषः गतपाठः प्रकरणस्यास्य आर्हीयप्रकरणस्यास्य तत्र तृतीयः पाठः आसीत्। अधुना तावत् तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य चतुर्थः पाठः तत्र भवति आरब्धः। तत्र अस्य पाठस्य आरम्भे अस्माभिः अग्रिमं सूत्रं पठ्यते। तच्च सूत्रं वर्तते एवम्। संख्याया अतिशदन्तायाः कन् इति वर्तते। तत्र प्रथमं पदं वर्तते संख्यायाः इति। तत् पदं पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। द्वितीयं पदं सूत्रे वर्तते अतिशदन्तायाः इति पदं संख्यायाः इति पदस्य विशेषणं भवति। अतः इदं पदमपि तत्र पञ्चम्यन्तम् एव भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। तृतीयं पदं भवति कन् इति। कन् इति तत्र विधीयमानं प्रथमान्तं भवति। तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तत्तु द्रक्ष्यामः। ततः पूर्वम् अतिशदन्तायाः इत्यस्य विग्रहः कथम्, अत्र विग्रहे विशेषः। अतः तं विग्रहञ्च स्वयमेव ग्रन्थकारः अत्र वदन् अस्ति। व्याख्याग्रन्थकारः कथयति तिश्च शश्च तिशतौ एवं खलु। तौ अन्ते यस्याः सा तिशदन्ता का संख्याविषये इदमुच्यमानं वर्तते। तिश्च शच्च, शच्च अर्थात् शत् च इत्यर्थः। तिश्च शत् च तिशतौ, तौ अन्ते यस्याः सा तिशदन्ता। कथयति अग्रे न तिशदन्ता अतिशदन्ता एवं खलु। तस्याः अतिशदन्तायाः एवं रीत्या अत्र अयं विग्रहः कर्तव्यः। प्रकृते द्वन्द्वगर्भबहुव्रीहिगर्भो नै तत्पुरुषसमासो भवति। पश्यन्तु, यतः आदौ सर्वादौ द्वन्द्वः कृतः, नाम आहत्य वस्तुतः अत्र नै तत्पुरुषसमासः, सर्वान्ते नै तत्पुरुषसमासः, परन्तु नै तत्पुरुषसमासस्यापि अन्तः सर्वादौ अत्र पश्यन्तु द्वन्द्वसमासः कृतः। तिश्च शच्च, तिश्च शच्च तिशतौ, सम्यक्। तिशतौ अन्ते न तिशतौ इति द्वन्द्वः जातः खलु, इतरेतरयोगद्वन्द्वः। तदनन्तरं तौ अन्ते, तौ नाम तिशतौ अन्ते यस्याः सा तिशदन्ता, बहुव्रीहिसमासः वर्तते। तदनन्तरं पुनः न तिशदन्ता अतिशदन्ता इति नै तत्पुरुषसमासः कृतः। अतः वस्तुतः इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिगर्भः नै तत्पुरुषसमासः अत्र भवति इति भावः। सम्यक्। अस्तु, प्रकृतसूत्रं प्रति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते अधिकाराः आयान्ति। अस्य सूत्रस्य अर्थः क्रियते। मूले पश्यन्तु,
संख्यायाः नाम संख्यावाचकः कश्चन शब्दः अथवा संख्यासंज्ञकः कश्चन शब्दः कन् स्यात् नाम कन् इति प्रत्ययः भवति आर्ह्ये अर्थे एवं खलु तदर्हति इत्यतः पूर्वं ये अर्थाः उक्ताः तेषु अर्थेषु गम्यमानेषु इति भावः आर्ह्ये अर्थे एवं खलु अग्रे उच्यते न तु त्यन्तशदन्तायाः नाम तादृशी संख्या परन्तु अत्र नापेक्षिता या संख्या त्यन्ता भवति अथवा शदन्ता भवति इत्यपि तत्र अस्माभिः अवधानं कर्तव्यम्। वा न वा? अतः त्यन्ता शदन्ता च या शब्दाः नाम बहवः संख्याः अस्माभिः श्रुताः खलु त्यन्ताः संख्या नाम ति अन्ते भवति यासां कथं 20 एवं खलु सा संख्या त्यन्ता वर्तते 29 इत्यतः आरभ्यते तत्र 29 इति एतावत् पर्यन्तं भवति ततः क्व 30 नास्ति 40 नास्ति 50 नास्ति 60 नास्ति 70 इति अस्ति पश्यन्तु 70 इति एषा संख्यापि त्यन्ता वर्तते अर्थात् ति अस्याः संख्यायाः अन्ते वर्तते तदनन्तरम् 80 एषा संख्या वर्तते अत्रापि ति इति अन्ते वर्तते सम्यक् 90 एषापि त्यन्ता संख्या एव वर्तते 20 70 80 90 इति चतुर्विधा संख्या त्यन्ता संख्या वर्तते अपि च आसां संख्यानाम् अन्ये भागाः अपि नाम यथा 29तः 29 यावत् एवं रीत्या दशताः संख्या 11 ताः संख्या अपि सर्वाः मध्यस्थाः अपि त्यन्ताः एव भवन्ति शदन्ताः पुनश्च वर्तन्ते यथा 30 अन्ते शत् अस्ति शत् 40 50 इमाः संख्याः शदन्ताः वर्तन्ते तर्हि एताः नापेक्षिताः एवं खलु संख्यायाः संख्यावाचकात् कस्माच्चित् कन् प्रत्ययः भवति आर्ह्ये अर्थे गम्यमाने इति चेत् सत्यं परन्तु संख्यावाचकः सः शब्दः तादृशः भवेत् यस्य अन्ते ति इति न भवेत् अथवा शत् इति न भवेत् इति अत्र सूत्रस्य आवश्यकता वर्तते सूत्रार्थः स्पष्टः मूले उक्तः अस्माभिः अवगतः इदानीम् उदाहरणं पश्यामः तत्र मूले उदाहरति पञ्चभिः क्रीतः पञ्चकः एवं खलु पञ्चभिः रूप्यकैः वा अथवा पञ्चभिः कैश्चिदपि वा यः क्रीतः कश्चन सः पञ्चकः भवति समीचीनं तर्हि अत्र पञ्चन् इति नकारान्तात् तत्र कन् प्रत्ययः भवति संख्यायाः अतिशन्तायाः कन् अतः तेन क्रीतम् इति अपि आर्ह्येषु अर्थेषु अन्तर्भवति इति कृत्वा तत्र पञ्चन् क न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण नकारस्य लोपः भवति पञ्चक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पञ्चकः इति रूपं तत्र सिद्धं भवति समीचीनम् तत्रैव उदाहरणान्तरं दत्तं बहुकः इति बहुशब्दोऽपि संख्यावाचकः वर्तते बहुगणबतुलति संख्या इति नियमद्वारा अतः तस्मादपि तत्र बहुभिः क्रीतः इत्यस्मिन् अर्थे बहुशब्दात् कनि सति बहु कनः क अवशिष्यते आदिवृद्धेः निमित्तानि तत्र न भवन्ति इति कृत्वा आदिवृद्धिप्रसङ्गोऽपि अत्र न भवति अतः बहुक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति बहुकः इति रूपं तत्र भवति सिद्धं सम्यक् अग्रे संख्यावाचकात् उदाहरणद्वयं साधितम् इदानीम् अग्रे उच्यते
त्यन्तायास्तु साप्ततिकः इति कथयति। सप्तति इति शब्दः इति संख्या तत्र त्यन्ता वर्तते। सम्यक्। अतः तत्र विग्रहः उच्यते सप्तत्या क्रीतः इत्यर्थः। कस्य? साप्ततिकः इत्यस्य अयं विग्रहः अत्र ज्ञातव्यः अथवा अर्थः एवं ज्ञातव्यः। सप्तत्या क्रीतः कथयति प्रकृते तु कन् न भवितुमर्हति, यतोहि अतिशदन्तायाः इत्युक्तं, नाम त्यन्ता एषा संख्या वर्तते इति अतः कृत्वा। अतः प्रकृते तेन क्रीतम् इत्यनेन सूत्रेण ठञ् इति प्रत्ययः भवति। एवं खलु? अतः सप्तति ठञ्, ठञः या ठकारः तस्य स्थाने इकादेशः, आदिवृद्धिः। साप्तति इका। इदानीं साप्तति इत्यत्र यः तकारोत्तरवर्ती इकारः वर्तते तस्य यस्य चैत्यनेन लोपः भवति। साप्तत् इक, साप्ततिक सुप्रत्ययः सस्य रूपे विसर्गे सति साप्ततिकः इति रूपं सिद्धं भवति। तर्हि सप्तत्या यः क्रीतः भवति सः साप्ततिकः भवति इति भावः। सम्यक्। शदन्तायाः उदाहरति मूले पश्यन्तः। शदन्तायाः चात्वारिंशत्कः इति कथयति। तत्रापि चत्वारिंशता क्रीतः इति विग्रहः भवति। चत्वारिंशत् इति एषा संख्या शदन्ता वर्तते, अर्थात् शत् अस्याः अन्ते वर्तते। अतः चत्वारिंशत् इति शब्दात् तत्र तेन क्रीतम् इत्यनेन ठञ् इति प्रत्ययः भवति, तस्य ठ इति अवशिष्यते। अत्र ठस्य इकादेशः न भवति, प्रत्युत ठकारः यः वर्तते तस्य स्थाने इसुसुक्तान्तात् कः इत्यनेन सूत्रेण कादेशः भवति। अतः तत्र चत्वारिंशत् का आदिवृद्धिस्तु भवत्येव। चात्वारिंशत्का सुप्रत्ययः सस्य रूपे विसर्गे सति चात्वारिंशत्कः इति रूपं तत्र सिद्धं भवति। सम्यक्। व्याख्याता तत्र चत्वारिंशता क्रीतमित्यर्थः तेन क्रीतम् इति ठञः ठस्य तकारात् परत्वात् कः तच्च सूत्रमस्माभिः पूर्वं पठितमेव। इसुसुक्तान्तात् कः इति। सम्यक्। इति अयं विशेषः अस्मिन् सूत्रे भवति संख्याया अतिशदन्तायाः कन् इत्यत्र। ततः अग्रिमं सूत्रम् अत्र उच्यते। तच्च भवति एवं वतोरिड्वा इति। संख्यायाः अतिशदन्तायाः कन् इत्यतः अग्रिममेव इदं सूत्रं भवति। तत्र वतोः इति प्रथमं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति वतु इत्यस्य। द्वितीयं पदमत्र भवति इट् इति। इट् इति प्रथमाविभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं भवति। प्रकृते संख्याया अतिशदन्तायाः कन् इत्यस्मात् सूत्रात् कन् इत्यनुवर्तते। तद् व्याख्यातापि कथयिष्यति। किञ्च ततः संख्यायाः अतिशदन्तायाः कन् इत्यस्मात् सूत्रात् प्रकृते सत्यं कन् इत्यनुवर्तते। ततः आर्हादुगोपुच्छसंख्यापरिमाणात् ठक् इत्यस्मात् सूत्रात् आर्हात् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। ततः व्याख्याता किं कथयति पश्यामः। वतोरित्यनेन प्रत्ययग्रहणपरिभाषया तदन्तं गृह्यते
एवं खलु वतु इति प्रत्ययः कः प्रत्ययः वतुप् इति प्रत्ययः अत्रैव तद्धितेषु एव अस्माभिः अग्रे सः प्रत्ययः पठिष्यते अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः वतुप् इति प्रत्ययेन वतुबन्तः शब्दः अत्र गृह्यते सम्यक् कन्निति प्रथमान्तम् अनुवृत्तं नाम गतसूत्रात् संख्यायाः तिषदन्तायाः कन् इत्युक्तमेव कथयति वतोः इति पञ्चमी एवं खलु तस्मादित्युत्तरस्य इति परिभाषया षष्ठ्यन्तं प्रकल्पयति एवं खलु नाम वतोः इत्यत्र पञ्चमी विभक्तिः अस्ति इति कृत्वा वतुप् इति प्रत्ययात् परस्य एवं खलु पञ्चमी निर्देशेन विधीयमानं कार्यं व्रणान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इति खलु वदामः अतः प्रकृते षष्ठ्यन्तं प्रकल्पयति नाम ततः परतः कश्चन वर्तते तस्य इति एतादृशम् अत्र अर्थं प्रकल्पयति इति भावः पञ्चमी तत्र श्रूयमाणा पञ्चमी इति तदाह वत्वन्त्वात् इति मूले पश्यन्तु वत्वन्तात् कनः इडुवा स्यात् इति नाम वत्वन्तः वतु प्रत्ययान्तः यः शब्दः तस्मात् परतः यः कन् प्रत्ययः तस्य कन् प्रत्ययस्य विकल्पेन इडागमः भवति इति भावः एवं खलु तत्र उदाह्रियते उदाहरणे इतोपि स्फुटता भविष्यति तत्र इट्पक्षीयम् उदाहरणं दत्तं वर्तते तावतिकः इड्रहितम् उदाहरणं प्रदत्तं वर्तते तावत्कः इति सम्यक् तत्र कथयति तावतिक इति अग्रे कथयति तावता क्रीडत्यर्थः कथयति यत्तदेतेभ्यः परिमाणे वतुप् इति अग्रे सूत्रं पठिष्यते इति वतुप् एतेन सूत्रेण वतुप् प्रत्ययः उच्यते सम्यक् कथयति बहुगणवतुडतिसंख्या इति संख्यासंज्ञायां बहुगणवतु वतु इति तत्र वतु इति पठ्यते एवं खलु वतुप्रत्ययान्तानामपि संख्यासंज्ञा विहिता वर्तते सूत्रकारेण एवं खलु तर्हि बहुगणवतुडतिसंख्या इति संख्यासंज्ञायाम् अग्रे कथयति संख्याया अतिशदन्तायाः इति नाम संख्यात्वं यदा वतुप्रत्ययान्तस्य सिद्धं तदा संख्याया अतिशदन्तायाः अपि च एषा संख्या त्यन्तापि नास्ति षदन्तापि नास्ति इति कृत्वा अत्र कन् प्रत्ययः भवति सम्यक् अतः तत्र तावत् क अपि च तावति शब्दः कथं सिद्धः यत्तदेतेभ्यः परिमाणे वतु इत्यनेन सूत्रेण वतुप् प्रत्ययः कृतः खलु तत् शब्दात् तत् वतुप् वतुपि परतः तकारोत्तरवर्ती यः अकारः वर्तते तस्य दीर्घः भवति एवं खलु तावत् इति लभ्यते वा न वा अतः प्रकृते तावत् क इत्यवस्था एवं कन् खलु विहिता सत्यं तावत् क इत्यवस्थायां यत् सूत्रम् अस्माभिः पठितं किं वतोरिड्वा तत्र कथयति तस्य इट् नाम तस्य इडागमः भवति इति भावः अतः तावत् कथयति अग्रे टित्वात् आद्यवयवः नाम इट् एषः टित् वर्तते इति कृत्वा तत्र क इत्यस्य आदौ आगत्य स्थास्यति इटः इ अवशिष्यते अतः तावत् इ क तावतिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तावतिकः इति रूपं सिद्धं भवति अयञ्च इडागमः वैकल्पिकः विकल्पेन भवति इति कृत्वा पक्षे अत्र इडागमः न भवति इति कृत्वा
तावत्कः इति रूपं सिद्धं भवति। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषः। ततः प्रकृते अग्रिमं सूत्रं पठ्यते। गतसूत्रे तावत् तद् शब्दात् परतः वतु प्रत्ययः खलु, तत्र सर्वनाम्नः इत्यनेन आत्वं भवति। एकवारं तत् सूत्रमपि पश्यन्तु, प्रायः तेन एव द स्थाने इति भवति, ततः सवर्णदीर्घः भवति, तावत् इति रूपं सिद्धं भवति। अस्तु, एतावानेव विशेषः अस्मिन् सूत्रे अत्र वर्तते। अधुना अग्रिमं सूत्रम् अत्र अस्माभिः पठ्यते। तच्च वर्तते एवं: 20-30भ्यां द्वुन्नसंज्ञायाम् इति। तत्र 20-30भ्याम् इति एकं पदं वर्तते। पञ्चमी विभक्तेः द्विवचनान्तं भवति। द्वुन् इति विधीयमानं प्रथमान्तं भवति। असंज्ञायाम् इति तृतीयं पदं सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनं। प्रकृते 20-30 20-30 ताभ्यां 20-30भ्याम् इत्येवं रीत्या इतरेतरयोगद्वन्द्वसमासः प्रथमे पदे ज्ञेयः। इदमेव च समस्तपदम् अत्र भवति। समीचीनं। तत्र तद्धिताः ततः विपूर्वं सङ्ख्यायाः अतिशदन्तायाः कन् इत्यस्मात् सूत्रात् कन् इत्यनुवर्तते। आरहादोपचसङ्ख्यापरिमाणार्थक इत्यस्मात् सूत्रात् आरहात् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च अत्र सूत्राणि अनुवर्तन्ते। समीचीनं। कथयति अग्रे व्याख्यातः। विशेषाः सन्ति अत्र। सूत्रार्थः ज्ञातव्यः वर्तते, परन्तु सूत्रार्थादपि प्राक् केचन विशेषाः अत्र वक्तुम् इष्यन्ते। किं कथयति? नन्वेकसूत्रत्वे 20-30भ्यां द्वुनेव स्यात्। नाम यदि एकमेव सूत्रमिदं स्यात्, किं 20-30भ्यां द्वुन्नसंज्ञायां, तर्हि तु 20 इति शब्दात् 30 इति शब्दात् च द्वुन् इति प्रत्ययः एव न, द्वुन् इत्येव प्रत्ययः स्यात्। परन्तु द्वुनेव अपेक्षितः इति नास्ति, कन्नपि विवक्षितः। अतः कथयति कन्तु न स्यात्। तर्हि आरम्भसामर्थ्यात् प्रकृतेः कनः अपवादः एषः स्यात्, द्वुन्। अतः 20-30भ्यां द्वुनेव स्यात्, कन्न स्यात्। अपेक्षितः कनपि, यतः कन्नन्तान्यपि रूपाणि अत्र दृश्यन्ते। सम्यक्। कथयति अतिशदन्तायाः इति निषेधः इत्यतः। नाम कन्न स्यात्, कन् कुतः न स्यात्, तत्र युक्तिः उच्यते। अतिशदन्तायाः नाम निषेधः खलु कृतः वर्तते। अत्र 20 शब्दः त्यन्तः वर्तते, 30 शब्दः शदन्तः वर्तते। अतः त्यन्तशदन्तयोः अनयोः तत्र अतिशदन्तायाः कन् इत्यनेन कन् वक्तुं न शक्यते। अपेक्षितस्तु आभ्यां कन्नपि वर्तते। तर्हि किं कर्तव्यं? कः सः उपायः आश्रयणीयः यद् आभ्यामपि कन् सिद्धः भवतु? एवं खलु। अतः तदेव कथयति। इत्यतः आह योगेति मूले पश्यन्तु। योगविभागः कर्तव्यः, नाम सूत्रस्य अस्य सूत्रद्वयं कर्तव्यम्। एवं खलु। कथयति व्याख्याता कथयति 20-30भ्याम् इत्येकं सूत्रं, नाम इति एकं सूत्रं भवतु, द्वुन्नसंज्ञायाम् इत्यपरम् इत्यर्थः। नाम एवं रीत्या सूत्रद्वयमत्र कर्तव्यं। सम्यक्।
कथयति आद्यं व्याचष्टे नाम प्रथमं यत् सूत्रम् अत्र वर्तते तद्व्याचष्टे नाम तस्य व्याख्यानं करोति अथवा तस्य व्याख्यां करोति। किं कथयति आभ्यां कं स्यादिति नाम 20-30 इति आभ्यां शब्दाभ्यां कन् प्रत्ययः स्यात् इति प्रथमस्य सूत्रस्य अर्थः भविष्यति। 20-30भ्यां तावदेव तत्र सङ्ख्यायादिजन्तायाः कन् इत्यतः कन् इत्यस्य अनुवर्तनं भवति। तदेव कथयन्नस्ति व्याख्याता सङ्ख्याया अतिजन्तायाः इत्यतः कन् इत्यनुवर्तते इति भावः। नाम तस्य सूत्रस्य सकाशात् तत्र कनः अनुवर्तनं भवति। अतः आभ्यां कन् स्यात् नाम 20 30 शब्दात् च कन् इति प्रत्ययः भवति इति प्रथमस्य सूत्रस्य विभाजितस्य प्रथमस्य सूत्रस्य अत्र नाम विभागात् परं लब्धं यत् प्रथमं सूत्रं तस्य अयम् अर्थः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति द्वितीयसूत्रे 20-30भ्याम् इत्यनुवृत्तिम् अभिप्रेत्याह नाम द्वितीयं सूत्रं किं वर्तते डुन्नसंज्ञायां तत्र प्रथमस्य सूत्रस्य अर्थात् 20-30भ्याम् इत्यस्य अनुवर्तनं भवति। तर्हि द्वितीयस्य सूत्रस्य तदेव कथयति द्वितीयसूत्रे 20-30भ्याम् इत्यनुवृत्तिम् अभिप्रेत्य आह नाम तस्य अनुवर्तनमत्र भवति। अतः तस्य सूत्रार्थं कथयति किम् असंज्ञायामिति मूले पश्यन्तु असंज्ञायां डुन् स्यात् असंज्ञायां डुन् इति प्रत्ययः भवति इति असंज्ञायां गम्यमानाय सम्यक् तत्र च उच्यते कनोपवादः नाम अयं डुन् कनः अपवादः भविष्यति। परन्तु कनः अपवादत्वम् अस्य सूत्रद्वयस्य स्वीकारात् परत एव ग्राह्यम् इति भावः सम्यक्। अतः नाम यदि एकमेव सूत्रं स्यात् सूत्रद्वयं न स्यात् तर्हि तु सर्वथापि कनः अपवादः एव तत्र बाधः एव भविष्यति। परन्तु योगविभागसामर्थ्यात् कनः अपि प्रवृत्तिः भविष्यति। असंज्ञायां तु कनः बाधः भविष्यति द्वितीयसूत्रकरणसामर्थ्यात् अर्थात् सर्वमपि इदं योगविभागसामर्थ्यादेव वर्तते इति भावः सम्यक्। कथयति आभ्याम् इति शेषः आभ्यां काभ्यां 20-30भ्याम् इति भावः समीचीनं। नाम इत्यपि अत्र योजनीयं नाम द्वितीयसूत्रे ताभ्यामेव अत्र डुन् उच्यमानः वर्तते इति भावः समीचीनं। क्रमशः उदाहरणानि उच्यन्ते। विंशकः इति प्रथमः शब्दः वर्तते तत्र उच्यते विंशत्या क्रीतः इत्यर्थः नाम 20 द्वारा यः क्रीतः भवति सः एवं खलु विंशकः। तर्हि 20 तत्र किं भवति डुन् अकादेशः एवं खलु विंशकः इत्यत्र 20 क्रीतः इत्यर्थः इति खलु कथयन्नस्ति। परन्तु अग्रे किं कथयन्नस्ति डुन् इत्यकादेशः न खलु सम्भवति। कस्य विंशक इति प्रयोगस्य विषये एषः कथयन्नस्ति वा न वा। यतः आदौ तु तत्र अस्माभिः कनः पक्षे खलु रूपं साधनीयं वर्तते। अतः तद् योगविभागद्वारा विंशकः इति शब्दः यः साधितः वर्तते एवं खलु आम् आम् आदौ डुनः पक्षे रूपं साध्यमानं वर्तते इति सम्यक् सम्यगेव 20 क्रीतः इत्यर्थः डुनः अकादेशः नाम 20 इति शब्दात् डुन् प्रत्ययः भवति डुनः वु अवशिष्यते योरनाको इत्यनेन सूत्रेण वु इत्यस्य स्थाने अक इति आदेशः क्रियते। का स्थितिः जायते 20 अक तदनन्तरं कथयति अग्रे तिविंशतेर्डिति इति सूत्रं पूर्वं पठितं प्रायः
तिविंशतिरिति इति टिशब्दस्य लोपः, नाम विंशति इत्यत्र यः ति इति वर्तते तस्य लोपः वर्तते। विंश अक इत्यवस्थायां तत्र यस्य इत्यनेन अकारस्य लोपः भवति। विंशि अक विंशक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति विंशकः इति रूपं सिद्धं भवति। एवं त्रिंशकः इत्यपि रूपं साधितं वर्तते। समीचीनं। तर्हि विंशकः इत्यत्र तु विंशत्या क्रीतः इति विग्रहः। त्रिंशकः इत्यत्र कथं विग्रहः? त्रिंशता क्रीतः इति विग्रहः। एवं खलु। तत्र 30 इति तृतीयान्तात् तदेव योगविभागसामर्थ्यात् डुन् इति प्रत्ययः भवति। 30 डुन्, 30 वु, 30 अक, नाम तस्य स्थाने अकादेशः भवति। तदेव व्याख्याता कथयति डुन् अकादेशः टेः इति टिलोपः। एवं खलु। टेः इत्यनेन सूत्रेण टेर्लोपः भवति, नाम टिभागः यः तत्र वर्तते 30 इत्यत्र अत् इति टिभागो भवति, तस्य लोपः भवति। त्रिंशक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति त्रिंशकः इति रूपं सिद्धं भवति। सम्यक्। अयं डुन् प्रत्ययः अयं तु असंज्ञायामेव भवति इत्युक्तं। डुन् असंज्ञायाम् इति खलु। कथयति आद्यसूत्रं परिशेषात् संज्ञायाम् इति अभिप्रेत्याह, नाम आद्यं नाम प्रथमं सूत्रं 20-30भ्याम् इति यत् सूत्रम् अस्माभिः रचितं तत्सूत्रं परिशेषात्, एवं खलु, संज्ञायां नाम संज्ञायामेव भवति इति अभिप्रेत्याह, नाम इति अभिप्रायं पुरस्कृत्य कथयति। किं संज्ञायां द्विती इति। तत्र मूले पश्यन्तु, संज्ञायां तु विंशतिकः। कुतः? यतोहि तत्र कन् भविष्यति विभक्तेन सूत्रेण प्रथमेन, योगविभागानन्तरं प्राप्तेन प्रथमेन सूत्रेण 20-30भ्याम् इत्यनेन। तर्हि तत्र विंशत्या क्रीतम् इत्येव विग्रहः। सम्यक्। कन् प्रत्ययः विंशतिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति विंशतिकः इति रूपं सिद्धं भवति। एवं खलु। अपि च त्रिंशत्कः इत्यत्रापि 30 शब्दात् टा इति प्रत्यये परतः अत्र क्रीतार्थः गम्यते वा न वा इति द्रष्टव्यं, यतः संज्ञायामिदमुच्यमानं वर्तते। एवं खलु। अतः क्रीताद्यर्थः अत्र अथवा अन्यः कश्चन युक्तियुक्तः अर्थः वा अत्र द्रष्टव्यः स्यात्। अतः केवलायां संज्ञायामेव अत्र कन्निर्वाह्यः। परन्तु अतिशदन्तायाः कन् इत्यतः यः कन् विहितः सः आर्ह्येषु केषुचित् अर्थेषु भवत्येव खलु। तेषु अर्थेषु सत्सु तत्र संज्ञा अपि गम्यमाना चेत् तर्हि सः कन्, सः एव च अत्र प्रथमं सूत्रं प्रति अनुवर्तते। अतः कश्चन युक्तः अर्थः अत्र ग्राह्यः आर्ह्येषु अर्थेषु उक्तः इति अहं चिन्तयामि। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं। कंसाट्टिठन् इति। तत्र सूत्रे द्वे पदे स्तः। कंसात् पञ्चमी विभक्तेः एकवचनान्तं भवति, टिठन् इति द्विवचनान्तं भवति। क्षन्तव्यः इति द्वितीयं पदं प्रथमान्तं भवति, प्रथमा विभक्तेः एकवचनान्तं भवति। कथयति इत्यादि स्पष्टं, नाम अस्मिन् विषये व्याख्यात्रा विषयः सरलः वर्तते, स्पष्टः वर्तते। स्पष्टत्वात् तत्र वक्तव्यम् इति किमपि नास्ति, अतः सर्वो विषयः स्पष्टः। परन्तु वयं तु वदिष्यामः। प्रकृते आर्हात् गोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यस्मात् सूत्रात् आर्हात् इत्यनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः, परश्च समर्थानां प्रथमाद्वा इति
एते अत्र अनुवर्तन्ते। सम्यक्। तत्र उच्यते, नाम सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः। व्याख्याता नैव ग्रन्थकारः तत्र मूले एव टिठन् इति प्रत्ययस्य विषये विशेषं कथयन्नस्ति। टो ङीवर्थः नाम प्रकृते टिठनि टकारः यः पठितः खलु सः ङीवर्थः वर्तते। नाम स्त्रीत्वविवक्षायां ङी प्रत्ययः भवतु, एतदर्थं टिठनः टिठन् टिट् कृतः। इकारः उच्चारणार्थः, नाम टिठनि यः इकारः वर्तते सः उच्चारणार्थः वर्तते। सम्यक्। तर्हि किम् अवशिष्टं? ठन् नकारस्य हलन्त्यमित्यनेन इतसंज्ञा भवति, आहत्य ठ इत्येव तत्र अवशिष्यते इति भावः। उदाह्रियते कंसिकः। तत्र कंसेन क्रीतः इत्यस्मिन् अर्थे कंसशब्दात् टिठन् इति प्रत्ययः भवति। अतः कंस ठ, कंस इक, कांस इक, कांस इक, कांसिक सुप्रत्ययः सस्य ऋत्वविसर्गे नैव आदिवृद्धिस्तु न भविष्यत्येव। अत्र मया प्रमादः कृतः, दोषः आचरितः। अतः आदिवृद्धेः तु प्रसङ्गः एव नास्ति, यतः निमित्तमेव किमपि नास्ति। अतः कंसिकः इति रूपं तत्र भवति सिद्धं। स्त्रियान्तु टिठनः टित्वात् टिड्ढाणैन्द्वयसजतग्निः मात्रचितयठक्टिङ्गिङ्कुरपः इत्यनेन सूत्रेण ङी प्रत्ययः भवति। अतः कंसिका ई भत्वात् अलोपः कंसिक् ई कंसिकी इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः अग्रे अत्र वार्तिकं पठ्यते। अर्धाच्चेति वक्तव्यम्। तत्र अर्धात् इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति, इति अव्ययं वक्तव्यमिति प्रथमान्तम्। नाम अर्ध इत्यस्मात् शब्दादपि टिठन् वक्तव्यः इति आर्ह्येषु अर्थेषु इति भावः। सम्यक्। यथा कंसशब्दात् आर्ह्येषु अर्थेषु टिठन् इति प्रत्ययः पठितः, तद्वत् अर्ध इत्यस्मादपि भवतु इति अर्थः। सम्यक्। तर्हि अर्धशब्दात् टिठनि पुंसि अर्धिकः इति रूपं भवति। अर्धेन क्रीतः इति विग्रहः। इति विग्रहे सति तृतीयान्तात् टिठनि सति अर्धिकः इति रूपं सिद्धं भवति। यथा कंसिकः तावदेव। स्त्रियां ङीपि सति अर्धिकी सुप्रत्ययः, हल्ङ्याजनसोर्लोपे सति अर्धिकी इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। अग्रे पुनः अत्र वार्तिकं वर्तते। कथमस्ति वार्तिकमिति चेत् कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा इति अस्ति। इदमपि वार्तिकं व्याख्यातराणां व्याख्यातम् अस्माभिः उच्यते। कार्षापणात् पञ्चम्यन्तं भवति, टिठन् प्रथमान्तं भवति, वक्तव्यः प्रथमान्तं भवति, प्रतिः इति प्रथमान्तं भवति, आदेशः इति प्रथमान्तं भवति, च इति अव्ययं भवति, वा इति अव्ययं भवति। कोऽर्थः? अर्थः अयं यत् कार्षापणशब्दः वर्तते, सम्यक्, तस्मात् टिठन् इति प्रत्ययः वक्तव्यः। समीचीनम्। अपि च एतावदेव कार्यं न, प्रकृते टिठिनी सति, नाम टिठन् प्रत्यये परतः सति प्रकृतिः या वर्तते, प्रकृतिः नाम कार्षापण इत्येव प्रकृतिः वर्तते। कार्षापण इति शब्दस्य स्थाने विकल्पेन प्रति इति आदेशः अपि वक्तव्यः। कार्षापणशब्दस्य स्थाने प्रति इति आदेशोऽपि भवति इति वार्तिकस्य अर्थः। सम्यक्। एवञ्च द्विविधं रूपम् अत्र अस्माकं सविधे लप्स्यते। द्विविधं न, चतुर्विधं।
नाम स्त्रियामपि यदि पश्यामः तर्हि प्रकृते कार्षापणेन क्रीतम् एवं कार्षापणेन क्रीतः पुंसि आदौ ठिठन् प्रत्ययः भवति, तस्य ठन् अवशिष्यते। कार्षापण ठ इकादेशः आदिवृद्धिप्रसङ्गः नास्ति। कार्षापण इक कार्षापणिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कार्षापणिकः इति रूपं सिद्धं भवति। समीचीनं। पक्षे तत्र टिठनः टित्वात् ङीपि सति कार्षापणिकी इत्यपि रूपं भवति इति अर्थः। सम्यक्। अपि च टिठनि सति विकल्पेन अस्य कार्षापण इति शब्दस्य स्थाने प्रति इति आदेशोऽपि वक्तव्यः। तर्हि प्रति इति आदेशे टिठिनि सति थस्य इकः प्रति इक यस्य चेतनेन इलोपः प्रत् इक प्रतिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति प्रतिकः इति रूपं भवति। स्त्रियां तु टिठनष्टित्वात् टिड्ढाण इत्यनेन ङीपि सति प्रतिकी इति रूपं सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। सम्यक्। अग्रे इदानीं वयं सूत्रं पठामः। तच्च एवं शूर्पादयञ्यतरस्याम् इति। तत्र शूर्पात् इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। ऐ इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकं पञ्चम्यन्तं विभक्तिप्रतिरूपकम् अव्ययं भवति। पञ्चम्यन्तं न, परन्तु अव्ययं सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। प्रकृतसूत्रं प्रति आर्हादगोपुच्छसंख्यापरिमाणात् ठक् इति ठक् अनुवर्तते। क्षन्तव्यः, तस्मात् आर्हात् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एते च इति इमानि च सूत्राणि अत्र अनुवर्तन्ते। समीचीनं। ततः सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः वर्तते। व्याख्याता कथयति आर्हियेष्वर्थेष्वित्यर्थः इति शेषः। नाम शूर्प इत्यस्मात् शब्दात् अन्यतरस्याम् अर्थात् विकल्पेन आर्हियेषु अर्थेषु विवक्षितेषु ऐ इति प्रत्ययः विकल्पेन भवति इत्यर्थः। तर्हि पक्षे अपरः औत्सर्गिकः ठञ् अपि भवति इत्यर्थः। सम्यक्। अतः अयः पक्षे एकं रूपं ठञश्च पक्षे एकं रूपम् अत्र भविष्यति। तदेव व्याख्याता कथयति शूर्पशब्दस्य परिमाणवाचित्वात् ठञ् प्राप्ते, नाम ठञ् प्रत्ययः प्राप्तः इति कृत्वा तदपवादः ऐ पक्षे विधीयते। नाम तदपवादः अत्र पक्षे ऐ प्रत्ययः विधीयते इत्यर्थः। एवं खलु। अतः परिमाणवाद नाम तदस्य परिमाणम् इत्यस्मिन् अर्थे औत्सर्गिकः ठञ् प्राप्तः इति भावः। अतः पक्षे नाम अत्र विकल्पेन ऐ भवति इति पक्षे ठञ् भवति इत्यर्थः। पक्षे ठञ् इत्युक्तमेव। समीचीनं। तत्र उदाहर्यते शौर्पं शौर्पिकं। तर्हि शूर्पेण क्रीतं शौर्पं। शूर्पशब्दात् ऐ प्रत्ययः भवति। तत्र आदिवृद्धौ शौर्प अलोपे सति शौर्प शौर्प। ततः तस्य पूर्वरूपादिकं च विधाय शौर्पम् इति रूपं भवति सिद्धं। ठञः पक्षे तु ठस्य एकादेशे सति शौर्प आदिवृद्धौ शौर्प इक अलोपः शौर्पिक सु पूर्वरूपं च विधाय शौर्पिकम् इति रूपं सिद्धं भवति। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयं
अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं शतमानविंशतिकसहस्रवसनादृण् इति। सूत्रे द्वे पदे स्तः। शतमानविंशतिकसहस्रवसनात् इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। अण् अण् इति प्रथमान्तं भवति। समीचीनं। विग्रहः ज्ञेयः आदौ। शतमानञ्च विंशतिकश्च सहस्रञ्च वसञ्च शतमानविंशतिकसहस्रवसनं तस्मात् शतमानविंशतिकसहस्रवसनात् पञ्चमी विभक्तेः एकवचनान्तमित्युक्तमेव। अण् इति प्रथमान्तं। ततः प्रकृते आर्हादुगोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यस्मात् सूत्रात् आर्हात् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा एते च तत्र अधिकाराः अत्र लभ्यन्ते। ततः प्रकृते उदाहरणानि साधनीयानि, नाम सूत्रार्थः अपि ज्ञातव्यः। सूत्रार्थः यद्यपि सरलः एव, शेषपूर्णेन सूत्रव्याख्या कृता वर्तते। मूले पश्यन्तु, एभ्यो ऽण् स्यात्। नाम एभ्यः केभ्यः? शतमानविंशतिकसहस्रवसन इत्येतेभ्यः शब्देभ्यः आर्ह्येष्वर्थेषु अण् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। मूले तत्र उच्यते ठञ् ठक्कनाम अपवादः। एवं कथम् उच्यते? ठञ् ठक् ठक् क ठञ् ठक् क एवं खलु वक्तव्यम्। ठञ् च ठक् च कश्च ठञ् ठक्काः तेषां ठञ् ठक्कानाम् इति खलु वक्तव्यम्। अतः लेखनदोषः इति मम भाति। ठञ् ठक्कानामपवादः इति वक्तव्यम्। ठञ् प्रत्ययस्य ठक् प्रत्ययस्य क इति प्रत्ययस्य च अयम् अपवादो भवति इति भावः। सम्यक्। एवं खलु प्राग्वतेष्ठञ् तेन ठञ् भवति। आर्हादुगोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यनेन ठक्। क प्रत्ययः नाम कनः एकदेशः क इति सङ्ख्याया अजन्तायाः कन् एव। सम्यक्। तर्हि तत्र उदाह्रियते शतमानेन क्रीतं शातमानम्। शतमानशब्दात् यथा यथं प्राप्ताः यः यः प्रत्ययः तस्य बाधः भवति, अणेव भवति इति। अण् इति भवति इति अपवादः एषः। शतमान अण् आदिवृद्धिः अलोपः शातमान सुप्रत्ययः तस्य अं पूर्वरूपं च विधाय शातमानम् इति रूपं सिद्धं भवति। अत्र ठञ् प्राप्तः नाम तदेव प्रकृते प्राग्वतेष्ठञ् इत्यनेन ठञ् प्राप्तः तस्य बाधः क्रियते इति भावः। अग्रे वैंशतिकं मूले पश्यन्तु। वैंशतिकं कथं विग्रहः? विंशत्या क्रीतं विंशतिकं। विंशत्या क्रीतं विंशतिकं वैंशतिकम् इति खलु? तर्हि विंशत्या क्रीतं वैंशतिकम्। अग्रे कथयति संज्ञाशब्दोऽयम् एवं खलु। विंशतिभ्याम् इति योगविभागात् कन् अस्तु कन् क्रियते। विंशतिकेन क्रीतम् इति विग्रहः। ओह् तथा। विंशत्या क्रीतम् एकः विषयः, विंशतिकेन क्रीतम् अपरः विषयः। नाम विंशत्या यत् क्रीतं यत्किमपि तेनापि यत् क्रीतं तत् वैंशतिकं भवति इति भावः। सम्यक्। अतः प्रकृते विंशतिक इति शब्दात् तत्र अणप्रत्ययः भवति इति भावः। विंशतिक अण आदिवृद्धिः
अरोपः वैंशतिक् वैंशतिक एवं खलु सु अं पूर्वरूपं च विधाय वैंशतिकम् इति रूपं सिद्धं भवति। सम्यक्। ततः अग्रे कथयति तत्र परिमाणविशेषस्य संज्ञा चेट्ठञ् प्राप्तः। नाम परिमाणविशेषस्य संज्ञा यदि उक्ता विवक्षिता तर्हि ठञ् प्राप्तः भवति। अन्यस्य संज्ञा चेत् ठक् प्राप्तः। अन्यस्य कस्यचित् संज्ञा तर्हि ठक् प्राप्तः। तण्ठयं तण्ठकञ्च प्रबाध्य प्रकृते अणेव भवति अतः वैंशतिकम् इति रूपं सिद्धं भवति इति भावः इत्यर्थः। समीचीनं। ततः अग्रे उदाहरणं साहस्रं। तत्र विग्रहं कथयति सहस्रेण क्रीतम् इति विग्रहः। कथयति संख्याया अतिजन्तायाः इति कन् प्राप्तः। नाम कन् प्राप्तः यतोहि त्यन्तोऽपि नास्ति अयं संख्याशब्दः, षदन्तोऽपि नास्ति, अतः कनं प्रबाध्य अण, अतः सहस्र अण साहस्र। साहस्र असाहस्र सु अं पूर्वरूपं च विधाय साहस्रम् इति रूपं सिद्धं भवति। वासनमिति तस्य विग्रहं प्रदर्श्यते। वसनेन क्रीतम् इति विग्रहः। अत्र ठक् प्राप्तः। तस्य तन् ठकं प्रबाध्य अत्र प्रकृतसूत्रेण अण भवति इति भावः। शतमानविंशतिकसहस्रवसनादरण इत्यनेन सूत्रेण इत्यर्थः। अतः वासनम् इति रूपं च तत्र सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तच्च एवम् अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम्। सूत्रे तत्र प्रथमं पदं भवति अध्यर्थपूर्वद्विगोः पञ्चम्यन्तं पञ्चमीविभक्तेः इदम् एकवचनान्तं भवति। लुक् इति द्वितीयं पदं भवति प्रथमान्तम्। असंज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। विग्रहम् अत्र पश्यामः। व्याख्याता विग्रहं कुर्वन्नस्ति, पश्यन्तु। अध्यर्थशब्दः पूर्वः यस्य सः अध्यर्थपूर्वः। अध्यर्थ इत्यस्यापि विग्रहम् अग्रे कथयिष्यति। तत्र नाम अध्यारूढम् अर्धं यस्मिन् सः अध्यर्थः इति अग्रे वदिष्यति प्रायः। अतः तादृशः सः अध्यर्थशब्दः यः वर्तते सः पूर्वः यस्य सः अध्यर्थपूर्वः इति भवति। स च अग्रे कथयन्नस्ति। स इत्येतदनन्तरं तत्र किञ्चित् असंहिता कर्तव्या। स च द्विगुश्च अर्थात् अध्यर्थपूर्वश्च द्विगुश्च। अध्यर्थपूर्वद्विगुः तस्मात् अध्यर्थपूर्वद्विगोः समाहारद्वन्द्वः वर्तते। तथापि समाहारद्वन्द्वे सत्यपि कथयन्नस्ति तत्र व्याख्याता समाहारद्वन्द्वात् पञ्चमी। नाम समाहारद्वन्द्वे सत्यपि सौत्रं पुंस्त्वं। नाम अत्र पुंस्त्वं यद् वर्तते तत् सौत्रं वर्तते। सौत्रत्वात् इदं पुंस्त्वमत्र उच्यते इति भावः। तदाह अध्यर्थपूर्वात् द्विगोश्चेति आर्हीयस्येति। सूत्रार्थं मूले कथयति, पश्यन्तु। अध्यर्थपूर्वात् द्विगोश्च परस्य आर्हीयस्य लुक् स्यात् इति सूत्रस्य अर्थः उक्तः। इतः परं वयम् अत्र उदाहरणानि द्रक्ष्यामः। व्याख्याता कथयति प्रत्यासत्तिलभ्यमिदम्। एवं खलु। नाम प्रत्यासत्ति नाम
प्रकरणप्रसङ्गनैकट्यात् अयम् अर्थः लब्धः। नाम अस्मिन् प्रकरणे इदं पठितं वर्तते, आर्हीयप्रकरणे इदं पठितं वर्तते, अतः आर्हीयप्रकरणे पठितत्वात् आर्हीयस्य लुक् स्यात् इति अर्थः लब्धः। वस्तुतः प्रत्यासत्ति इत्यस्य सामीप्यम् इत्यर्थः भवति। तर्हि समीपस्थः अर्थः अत्र कः? आर्हीयः समीपस्थः प्रत्ययः अत्र कः? आर्हीयः एव प्रत्ययः खलु, यस्य प्रसङ्गः जायमानः वर्तते। अतः सः अर्थः एवम् अत्र लभ्यते इति भावः। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे तावत् एतावानेव विशेषः अत्र पठ्यते। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य चतुर्थः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।